असितकृतं श्रीशिवस्तोत्रम्। असित उवाच। जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च योगीन्द्राणां च योगीन्द्र गुरूणां गुरवे नमः। मृत्योर्मृत्युस्वरूपेण मृत्युसंसारखण्डना मृत्योरीश मृत्युबीज मृत्युञ्जय नमोऽस्तु ते। कालरूपं कलयतां कालकालेश कारणा कालादतीतकालस्य कालकाल नमोऽस्तु ते। गुणातीत गुणाधारा गुणबीज गुणात्मका गुणीश गुणिनां बीज गुणिनां गुरवे नमः। ब्रह्मस्वरूप ब्रह्मज्ञ ब्रह्मभावे च तत्परा ब्रह्मबीजस्वरूपेण ब्रह्मबीज नमोऽस्तु ते। इति स्तुत्वा शिवं नत्वा पुरस्तस्थौ मुनीश्वरः दीनवत्साश्रुनेत्रश्च पुलकाञ्चितविग्रहः। असितेन कृतं स्तोत्रं भक्तियुक्तश्च यः पठेत् वर्षम् एकं हविष्यासि शङ्करस्य महात्मनः। स लभेद्वैष्णवं पुत्रं ज्ञानिनं चिरजीविनं भवेद्धनाढ्यो दुःखी च मूको भवति पण्डितः। अभार्यो लभते भार्यां सुशीलां च पतिव्रताम् इह लोके सुखं भुक्त्वा यात्यन्ते शिवसन्निधिम्। इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे प्रचेतसा स्वपुत्राय असिताय दत्तमुत्तमम्। असित उवाच। जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च योगीन्द्राणां च योगीन्द्र गुरूणां गुरवे नमः। मृत्योर्मृत्युस्वरूपेण मृत्युसंसारखण्डना मृत्योरीश मृत्युबीज मृत्युञ्जय नमोऽस्तु ते। कालरूपं कलयतां कालकालेश कारणा कालादतीतकालस्य कालकाल नमोऽस्तु ते। गुणातीत गुणाधारा गुणबीज गुणात्मका गुणीश गुणिनां बीज गुणिनां गुरवे नमः। ब्रह्मस्वरूप ब्रह्मज्ञ ब्रह्मभावे च तत्परा ब्रह्मबीजस्वरूपेण ब्रह्मबीज नमोऽस्तु ते। इति स्तुत्वा शिवं नत्वा पुरस्तस्थौ मुनीश्वरः दीनवत्साश्रुनेत्रश्च पुलकाञ्चितविग्रहः। असितेन कृतं स्तोत्रं भक्तियुक्तश्च यः पठेत् वर्षम् एकं हविष्यासि शङ्करस्य महात्मनः। स लभेद्वैष्णवं पुत्रं ज्ञानिनं चिरजीविनं भवेद्धनाढ्यो दुःखी च मूको भवति पण्डितः। अभार्यो लभते भार्यां सुशीलां च पतिव्रताम् इह लोके सुखं भुक्त्वा यात्यन्ते शिवसन्निधिम्। इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे प्रचेतसा स्वपुत्राय असिताय दत्तमुत्तमम्। असित उवाच। जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च योगीन्द्राणां च योगीन्द्र गुरूणां गुरवे नमः। मृत्योर्मृत्युस्वरूपेण मृत्युसंसारखण्डना मृत्योरीश मृत्युबीज मृत्युञ्जय नमोऽस्तु ते। कालरूपं कलयतां कालकालेश कारणा कालादतीतकालस्य कालकाल नमोऽस्तु ते। गुणातीत गुणाधारा गुणबीज गुणात्मका गुणीश गुणिनां बीज गुणिनां गुरवे नमः। ब्रह्मस्वरूप ब्रह्मज्ञ। ब्रह्मभावे च तत्परा ब्रह्मबीजस्वरूपेण ब्रह्मबीज नमोऽस्तु ते। इति स्तुत्वा शिवं नत्वा पुरस्तस्थौ मुनीश्वरः। दीनवत्साश्रुनेत्रश्च पुलकाञ्चितविग्रहः। असितेन कृतं स्तोत्रं भक्तियुक्तश्च यः पठेत् वर्षम् एकं हविष्यासि शङ्करस्य महात्मनः। स लभेद्वैष्णवं पुत्रं ज्ञानिनं चिरजीविनं भवेद्धनाढ्यो दुःखी च मूको भवति पण्डितः। अभार्यो लभते भार्यां सुशीलां च पतिव्रताम्। इह लोके सुखं भुक्त्वा यात्यन्ते शिवसन्निधिम्। इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे। प्रचेतसा स्वपुत्राय असिताय दत्तमुत्तमम्। असित उवाच जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च योगीन्द्राणां च योगीन्द्र गुरूणां गुरवे नमः। मृत्योर्मृत्युस्वरूपेण मृत्युसंसारखण्डना मृत्योरीश मृत्युबीज मृत्युञ्जय नमोऽस्तु ते। कालरूपं कलयतां कालकालेशकारणा कालादतीतकालस्य कालकाल नमोऽस्तु ते। गुणातीतगुणाधारा गुणबीजगुणात्मका गुणीश गुणिनां बीज गुणिनां गुरवे नमः। ब्रह्मस्वरूप ब्रह्मज्ञ ब्रह्मभावे च तत्परा ब्रह्मबीजस्वरूपेण ब्रह्मबीज नमोऽस्तु ते। इति स्तुत्वा शिवं नत्वा पुरस्तस्थौ मुनीश्वरः। दीनवत्साश्रुनेत्रश्च पुलकाञ्चितविग्रहः। असितेन कृतं स्तोत्रं भक्तियुक्तश्च यः पठेत् वर्षम् एकं हविष्यासि शङ्करस्य महात्मनः। स लभेद्वैष्णवं पुत्रं ज्ञानिनं चिरजीविनं भवेद्धनाढ्यो दुःखी च मूको भवति पण्डितः। अभार्यो लभते भार्यां सुशीलां च पतिव्रताम्। इह लोके सुखं भुक्त्वा यात्यन्ते शिवसन्निधिम्। इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे। प्रचेतसा स्वपुत्राय असिताय दत्तमुत्तमम्। असित उवाच जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च योगीन्द्राणां च योगीन्द्र गुरूणां गुरवे नमः। मृत्योर्मृत्युस्वरूपेण मृत्युसंसारखण्डना मृत्योरीश मृत्युबीज मृत्युञ्जय नमोऽस्तु ते। कालरूपं कलयतां कालकालेशकारणा कालादतीतकालस्य कालकाल नमोऽस्तु ते। गुणातीतगुणाधारा गुणबीजगुणात्मका गुणीश गुणिनां बीज गुणिनां गुरवे नमः। ब्रह्मस्वरूप ब्रह्मज्ञ ब्रह्मभावे च तत्परा ब्रह्मबीजस्वरूपेण ब्रह्मबीज नमोऽस्तु ते। इति स्तुत्वा शिवं नत्वा पुरस्तस्थौ मुनीश्वरः। दीनवत्साश्रुनेत्रश्च पुलकाञ्चितविग्रहः। असितेन कृतं स्तोत्रं भक्तियुक्तश्च यः पठेत् वर्षम् एकं हविष्यासि शङ्करस्य महात्मनः। स लभेद्वैष्णवं पुत्रं ज्ञानिनं चिरजीविनं भवेद्धनाढ्यो दुःखी च मूको भवति पण्डितः। अभार्यो लभते भार्यां सुशीलां च पतिव्रताम्। इह लोके सुखं भुक्त्वा यात्यन्ते शिवसन्निधिम्। इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे। प्रचेतसा स्वपुत्राय असिताय दत्तमुत्तमम्। असित उवाच। जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च योगीन्द्राणां च योगीन्द्र गुरूणां गुरवे नमः। मृत्योर्मृत्युस्वरूपेण मृत्युसंसारखण्डना मृत्योरीश मृत्युबीज मृत्युञ्जय नमोऽस्तु ते। कालरूपं कलयतां कालकालेश कारणा कालादतीतकालस्य कालकाल नमोऽस्तु ते। गुणातीत गुणाधार गुणबीज गुणात्मका गुणीश गुणिनां बीज गुणिनां गुरवे नमः। ब्रह्मस्वरूप ब्रह्मज्ञ ब्रह्मभावे च तत्परा ब्रह्मबीजस्वरूपेण ब्रह्मबीज नमोऽस्तु ते। इति स्तुत्वा शिवं नत्वा पुरस्तस्थौ मुनीश्वरः। दीनवत्साश्रुनेत्रश्च पुलकाञ्चितविग्रहः। असितेन कृतं स्तोत्रं भक्तियुक्तश्च यः पठेत् वर्षम् एकं हविष्यासि शङ्करस्य महात्मनः। स लभेद्वैष्णवं पुत्रं ज्ञानिनं चिरजीविनं भवेद्धनाढ्यो दुःखी च मूको भवति पण्डितः। अभार्यो लभते भार्यां सुशीलां च पतिव्रताम्। इह लोके सुखं भुक्त्वा यात्यन्ते शिवसन्निधिम्। इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे। प्रचेतसा स्वपुत्राय असिताय दत्तमुत्तमम्। असित उवाच। जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च योगीन्द्राणां च योगीन्द्र गुरूणां गुरवे नमः। मृत्योर्मृत्युस्वरूपेण मृत्युसंसारखण्डना मृत्योरीश मृत्युबीज मृत्युञ्जय नमोऽस्तु ते। कालरूपं कलयतां कालकालेश कारणा कालादतीतकालस्य कालकाल नमोऽस्तु ते। गुणातीत गुणाधार गुणबीज गुणात्मका गुणीश गुणिनां बीज गुणिनां गुरवे नमः। ब्रह्मस्वरूप ब्रह्मज्ञ ब्रह्मभावे च तत्परा ब्रह्मबीजस्वरूपेण ब्रह्मबीज नमोऽस्तु ते। इति स्तुत्वा शिवं नत्वा पुरस्तस्थौ मुनीश्वरः। दीनवत्साश्रुनेत्रश्च पुलकाञ्चितविग्रहः। असितेन कृतं स्तोत्रं भक्तियुक्तश्च यः पठेत् वर्षम् एकं हविष्यासि शङ्करस्य महात्मनः। स लभेद्वैष्णवं पुत्रं ज्ञानिनं चिरजीविनं भवेद्धनाढ्यो दुःखी च मूको भवति पण्डितः। अभार्यो लभते भार्यां सुशीलां च पतिव्रताम्। इह लोके सुखं भुक्त्वा यात्यन्ते शिवसन्निधिम्। इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे। प्रचेतसा स्वपुत्राय असिताय दत्तमुत्तमम्। असित उवाच। जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च योगीन्द्राणां च योगीन्द्र गुरूणां गुरवे नमः। मृत्योर्मृत्युस्वरूपेण मृत्युसंसारखण्डना मृत्योरीश मृत्युबीज मृत्युञ्जय नमोऽस्तु ते। कालरूपं कलयतां कालकालेश कारणा कालादतीतकालस्य कालकाल नमोऽस्तु ते। गुणातीत गुणाधार गुणबीज गुणात्मका गुणीश गुणिनां बीज गुणिनां गुरवे नमः। ब्रह्मस्वरूप ब्रह्मज्ञ ब्रह्मभावे च तत्परा ब्रह्मबीजस्वरूपेण ब्रह्मबीज नमोऽस्तु ते। इति स्तुत्वा शिवं नत्वा पुरस्तस्थौ मुनीश्वरः। दीनवत्साश्रुनेत्रश्च पुलकाञ्चितविग्रहः। असितेन कृतं स्तोत्रं भक्तियुक्तश्च यः पठेत् वर्षम् एकं हविष्यासि शङ्करस्य महात्मनः। स लभेद्वैष्णवं पुत्रं ज्ञानिनं चिरजीविनं भवेद्धनाढ्यो दुःखी च मूको भवति पण्डितः। अभार्यो लभते भार्यां सुशीलां च पतिव्रताम्। इह लोके सुखं भुक्त्वा यात्यन्ते शिवसन्निधिम्। इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे। प्रचेतसा स्वपुत्राय असिताय दत्तमुत्तमम्। असित उवाच जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च योगीन्द्राणां च योगीन्द्र गुरूणां गुरवे नमः। मृत्योर्मृत्युस्वरूपेण मृत्युसंसारखण्डना मृत्योरीश मृत्युबीज मृत्युञ्जय नमोऽस्तु ते। कालरूपं कलयतां कालकालेश कारणा कालादतीतकालस्य कालकाल नमोऽस्तु ते। गुणातीतगुणाधार गुणबीज गुणात्मका गुणीश गुणिनां बीज गुणिनां गुरवे नमः। ब्रह्मस्वरूप ब्रह्मज्ञ ब्रह्मभावे च तत्परा ब्रह्मबीजस्वरूपेण ब्रह्मबीज नमोऽस्तु ते। इति स्तुत्वा शिवं नत्वा पुरस्तस्थौ मुनीश्वरः। दीनवत्साश्रुनेत्रश्च पुलकाञ्चितविग्रहः। असितेन कृतं स्तोत्रं भक्तियुक्तश्च यः पठेत् वर्षम् एकं हविष्यासि शङ्करस्य महात्मनः। स लभेद्वैष्णवं पुत्रं ज्ञानिनं चिरजीविनं भवेद्धनाढ्यो दुःखी च मूको भवति पण्डितः। अभार्यो लभते भार्यां सुशीलां च पतिव्रताम्। इह लोके सुखं भुक्त्वा यात्यन्ते शिवसन्निधिम्। इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे। प्रचेतसा स्वपुत्राय असिताय दत्तमुत्तमम्। असित उवाच जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च योगीन्द्राणां च योगीन्द्र गुरूणां गुरवे नमः। मृत्योर्मृत्युस्वरूपेण मृत्युसंसारखण्डना मृत्योरीश मृत्युबीज मृत्युञ्जय नमोऽस्तु ते। कालरूपं कलयतां कालकालेश कारणा कालादतीतकालस्य कालकाल नमोऽस्तु ते। गुणातीतगुणाधार गुणबीज गुणात्मका गुणीश गुणिनां बीज गुणिनां गुरवे नमः। ब्रह्मस्वरूप ब्रह्मज्ञ ब्रह्मभावे च तत्परा ब्रह्मबीजस्वरूपेण ब्रह्मबीज नमोऽस्तु ते। इति स्तुत्वा शिवं नत्वा पुरस्तस्थौ मुनीश्वरः। दीनवत्साश्रुनेत्रश्च पुलकाञ्चितविग्रहः। असितेन कृतं स्तोत्रं भक्तियुक्तश्च यः पठेत् वर्षम् एकं हविष्यासि शङ्करस्य महात्मनः। स लभेद्वैष्णवं पुत्रं ज्ञानिनं चिरजीविनं भवेद्धनाढ्यो दुःखी च मूको भवति पण्डितः। अभार्यो लभते भार्यां सुशीलां च पतिव्रताम्। इह लोके सुखं भुक्त्वा यात्यन्ते शिवसन्निधिम्। इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे प्रचेतसा स्वपुत्राय असिताय दत्तमुत्तमम्। असित उवाच जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च योगीन्द्राणां च योगीन्द्र गुरूणां गुरवे नमः। मृत्योर्मृत्युस्वरूपेण मृत्युसंसारखण्डना मृत्योरीश मृत्युबीज मृत्युञ्जय नमोऽस्तु ते। कालरूपं कलयतां कालकालेश कारणा कालादतीतकालस्य कालकाल नमोऽस्तु ते। गुणातीत गुणाधारा गुणबीज गुणात्मका गुणीश गुणिनां बीज गुणिनां गुरवे नमः। ब्रह्मस्वरूप ब्रह्मज्ञ ब्रह्मभावे च तत्परा ब्रह्मबीजस्वरूपेण ब्रह्मबीज नमोऽस्तु ते। इति स्तुत्वा शिवं नत्वा पुरस्तस्थौ मुनीश्वरः दीनवत्साश्रुनेत्रश्च पुलकाञ्चितविग्रहः। असितेन कृतं स्तोत्रं भक्तियुक्तश्च यः पठेत् वर्षम् एकं हविष्यासि शङ्करस्य महात्मनः। स लभेद्वैष्णवं पुत्रं ज्ञानिनं चिरजीविनं भवेद्धनाढ्यो दुःखी च मूको भवति पण्डितः। अभार्यो लभते भार्यां सुशीलां च पतिव्रताम्। इह लोके सुखं भुक्त्वा यात्यन्ते शिवसन्निधिम्। इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे प्रचेतसा स्वपुत्राय असिताय दत्तमुत्तमम्। श्रीब्रह्मवैवर्तपुराणे श्रीकृष्णजन्मखण्डे असितकृतं श्रीशिवस्तोत्रं श्रीशिवार्पणमस्तु। अथ श्रीपाशुपतास्त्रस्तोत्रम्। ईश्वर उवाच वक्षे पाशुपतास्त्रेण शान्तिजापादिपूर्वतः पादतः पूर्वनाशो हि फडन्तं चापदादिनोत्। ॐ नमो भगवते महापाशुपतायातुलबलवीर्यपराक्रमाय त्रिपञ्चनयनाय नानारूपाय नानाप्रहरणोद्यताय सर्वाङ्गरक्ताय भिन्नाञ्जनचयप्रख्याय शमशानवेतालप्रियाय सर्वविघ्ननिक्रन्तनरताय सर्वसिद्धिप्रदाय भक्तानुकम्पिने असङ्ख्यवक्त्रभुजापादाय तस्मिन् सिद्धाय वेतालवित्रासिने शाकिनीशोभजनकाय व्याधिनिग्रहकारिणे पापभञ्जनाय सूर्यसोमाग्निनेत्राय विष्णुकवचाय खड्गवज्रहस्ताय यमदण्डवरुणापाशाय रुद्रशूलाय ज्वलजिह्वाय सर्वरोगविद्रावणाय ग्रहनिग्रहकारिणे दुष्टनागक्षयकारिणे ॐ कृष्णपिङ्गलाय फट्, हूङ्कारास्त्राय फट्, वज्रहस्ताय फट्, शक्तये फट्, दण्डाय फट्, यमाय फट्, खड्गाय फट्, निर्ऋताय फट्, वरुणाय फट्, वज्राय फट्, पाशाय फट्, ध्वजाय फट्, अंकुशाय फट्, गदायै फट्, कुबेराय फट्, त्रिशूलाय फट्, मुदगराय फट्, चक्राय फट्, पद्माय फट्, नागास्त्राय फट्, ईशानाय फट्, खेटकास्त्राय फट्, मुण्डाय फट्, मुण्डास्त्राय फट्, कङ्कालास्त्राय फट्, पिच्छिकास्त्राय फट्, शूरिकास्त्राय फट्, ब्रह्मास्त्राय फट्, शक्त्यस्त्राय फट्, गणास्त्राय फट्, सिद्धास्त्राय फट्, पिलिपिच्छास्त्राय फट्, गन्धर्वास्त्राय फट्, पूर्वास्त्रायै फट्, दक्षिणास्त्राय फट्, वामास्त्राय फट्, पश्चिमास्त्राय फट्, मन्त्रासाय फट्, शाकिन्यस्त्राय फट्, योगिन्यस्त्राय फट्, दण्डास्त्राय फट्, महादण्डास्त्राय फट्, नागास्त्राय फट्, शिवास्त्राय फट्, ईशानास्त्राय फट्, पुरुषास्त्राय फट्, अघोरास्त्राय फट्, सद्योजातास्त्राय फट्, हृदयास्त्राय फट्, महास्त्राय फट्, गरुडास्त्राय फट्, राक्षसास्त्राय फट्, दानवास्त्राय फट्, श्याम नरसिंहास्त्राय फट्, त्वष्ट्रास्त्राय फट्, सर्वास्त्राय फट्, खः फट्, नः फट्, वः फट्, पः फट्, फः फट्, मः फट्, श्रीः फट्, फेः फट्, भूः फट्, भुवः फट्, स्वः फट्, मः फट्, जनः फट्, तपः फट्, सत्यं फट्, सर्वलोक फट्, सर्वपाताल फट्, सर्वतत्त्व फट्, सर्वप्राण फट्, सर्वनाडी फट्, सर्वकारण फट्, सर्वदेव फट्, ह्रीं फट्, श्रीं फट्, हूं फट्, स्रों फट्, स्त्रां फट्, लां फट्, वैराग्याय फट्, मायास्त्राय फट्, कामास्त्राय फट्, क्षेत्रपालास्त्राय फट्, हुंकारास्त्राय फट्, भास्करास्त्राय फट्, चंद्रास्त्राय फट्, विघ्नेश्वरास्त्राय फट्, गौः गां फट्, क्रों ख्रौं फट्, ह्रां ह्रौं फट्, भ्रामय भ्रामय फट्, संतापय संतापय फट्, छादय छादय फट्, उन्मूलय उन्मूलय फट्, त्रासय त्रासय फट्, संजीवय संजीवय फट्, विद्रावय विद्रावय फट्, सर्वदुरितं नाशय नाशय फट्, सकृदावर्तनादेव सर्वविघ्नान् विनाशयेत्, शतावर्तेन चोत्पातान् रणादौ विजयी भवेत्, घृतगुग्गुलहोमाच्च आसाध्यानपि साधयेत्, पठनात् सर्वशान्तिः स्यात् शस्त्रापाशुपतस्य च। ईश्वर उवाच। वक्षे पाशुपतास्त्रेण शान्तिजापादिपूर्वतः पादतः पूर्वनाशो हि फडन्तं चापदादिनोत्। ॐ नमो भगवते महापाशुपतायातुलबलवीर्यपराक्रमाय त्रिपञ्चनयनाय नानारूपाय नानाप्रहरणोद्यताय सर्वाङ्गरक्ताय भिन्नाञ्जनचयप्रख्याय शमशानवेतालप्रियाय सर्वविघ्ननिक्रन्तनरताय सर्वसिद्धिप्रदाय भक्तानुकम्पिने असंख्यवक्त्रभुजापादाय तस्मिन् सिद्धाय वेतालवित्रासिने शाकिनी शोभजनकाय व्याधिनिग्रहकारिणे पापभञ्जनाय सूर्यसोमाग्निनेत्राय विष्णुकवचाय खड्गवज्रहस्ताय यमदण्डवरुणापाशाय रुद्रशूलाय ज्वलजिह्वाय सर्वरोगविद्रावणाय ग्रहनिग्रहकारिणे दुष्टनागक्षयकारिणे ॐ कृष्णपिङ्गलाय फट्, हुंकारास्त्राय फट्, वज्रहस्ताय फट्, शक्तये फट्, दण्डाय फट्, यमाय फट्, खड्गाय फट्, नैर्ऋताय फट्, वरुणाय फट्, वज्राय फट्, पाशाय फट्, ध्वजाय फट्, अंकुशाय फट्, गदायै फट्, कुबेराय फट्, त्रिशूलाय फट्, मुद्गराय फट्, चक्राय फट्, पद्माय फट्, नागास्त्राय फट्, ईशानाय फट्, खेटकास्त्राय फट्, मुण्डाय फट्, मुण्डास्त्राय फट्, कङ्कालास्त्राय फट्, पिच्छिकास्त्राय फट्, शूरिकास्त्राय फट्, ब्रह्मास्त्राय फट्, शक्त्यस्त्राय फट्, गणास्त्राय फट्, सिद्धास्त्राय फट्, पिलिपिच्छास्त्राय फट्, गन्धर्वास्त्राय फट्, पूर्वास्त्रायै फट्, दक्षिणास्त्राय फट्, वामास्त्राय फट्, पश्चिमास्त्राय फट्, मन्त्रासाय फट्, शाकिन्यस्त्राय फट्, योगिन्यस्त्राय फट्, दण्डास्त्राय फट्, महादण्डास्त्राय फट्, नागास्त्राय फट्, शिवास्त्राय फट्, ईशानास्त्राय फट्, पुरुषास्त्राय फट्, अघोरास्त्राय फट्, सद्योजातास्त्राय फट्, हृदयास्त्राय फट्, महास्त्राय फट्, गरुडास्त्राय फट्, राक्षसास्त्राय फट्, दानवास्त्राय फट्, श्याम नरसिंहास्त्राय फट्, त्वष्ट्रास्त्राय फट्, सर्वास्त्राय फट्, खः फट्, नः फट्, वः फट्, पः फट्, फः फट्, मः फट्, श्रीः फट्, फेः फट्, भूः फट्, भुवः फट्, स्वः फट्, मः फट्, जनः फट्, तपः फट्, सत्यं फट्, सर्वलोक फट्, सर्वपाताल फट्, सर्वतत्त्व फट्, सर्वप्राण फट्, सर्वनाडी फट्, सर्वकारण फट्, सर्वदेव फट्, ह्रीं फट्, श्रीं फट्, हूं फट्, श्रों फट्, स्त्रां फट्, लां फट्, वैराग्याय फट्, मायास्त्राय फट्, कामास्त्राय फट्, क्षेत्रपालास्त्राय फट्, हुंकारास्त्राय फट्, भास्करास्त्राय फट्, चंद्रास्त्राय फट्, विघ्नेश्वरास्त्राय फट्, गौह गां फट्, क्रों ख्रौं फट्, ह्रां ह्रौं फट्, भ्रामय भ्रामय फट्, संतापय संतापय फट्, छादय छादय फट्, उन्मूलय उन्मूलय फट्, त्रासय त्रासय फट्, संजीवय संजीवय फट्, विद्रावय विद्रावय फट्, सर्वदुरितं नाशय नाशय फट्, सकृदावर्तनादेव सर्वविघ्नान् विनाशयेत्, शतावर्तेन चोत्पातान् रणादौ विजयी भवेत्, घृतगुग्गुलहोमाच्च आसाध्यानपि साधयेत्, पठनात् सर्वशान्तिः स्यात् शस्त्रापाशुपतस्य च। ईश्वर उवाच। वक्षे पाशुपतास्त्रेण शान्तिजापादिपूर्वतः पादतः पूर्वनाशो हि फडन्तं चापदादिनोत्। ॐ नमो भगवते महापाशुपतायातुलबलवीर्यपराक्रमाय त्रिपञ्चनयनाय नानारूपाय नानाप्रहरणोद्यताय सर्वाङ्गरक्ताय भिन्नाञ्जनचयप्रख्याय शमशानवेतालप्रियाय सर्वविघ्ननिक्रन्तनरताय सर्वसिद्धिप्रदाय भक्तानुकम्पिने असंख्यवक्त्रभुजापादाय तस्मिन् सिद्धाय वेतालवित्रासिने शाकिनी शोभजनकाय व्याधिनिग्रहकारिणे पापभञ्जनाय सूर्यसोमाग्निनेत्राय विष्णुकवचाय खड्गवज्रहस्ताय यमदण्डवरुणापाशाय रुद्रशूलाय ज्वलजिह्वाय सर्वरोगविद्रावणाय ग्रहनिग्रहकारिणे दुष्टनागक्षयकारिणे ॐ कृष्णपिङ्गलाय फट्, हुंकारास्त्राय फट्, वज्रहस्ताय फट्, शक्तये फट्, दण्डाय फट्, यमाय फट्, खड्गाय फट्, नैर्ऋताय फट्, वरुणाय फट्, वज्राय फट्, पाशाय फट्, ध्वजाय फट्, अंकुशाय फट्, गदायै फट्, कुबेराय फट्, त्रिशूलाय फट्, मुद्गराय फट्, चक्राय फट्, पद्माय फट्, नागास्त्राय फट्, ईशानाय फट्, खेटकास्त्राय फट्, मुण्डाय फट्, मुण्डास्त्राय फट्, कंकालास्त्राय फट्, पिच्छिकास्त्राय फट्, शूरिकास्त्राय फट्, ब्रह्मास्त्राय फट्, शक्त्यस्त्राय फट्, गणास्त्राय फट्, सिद्धास्त्राय फट्, पिलिपिच्छास्त्राय फट्, गन्धर्वास्त्राय फट्, पूर्वास्त्रायै फट्, दक्षिणास्त्राय फट्, वामास्त्राय फट्, पश्चिमास्त्राय फट्, मन्त्रासाय फट्, शाकिन्यस्त्राय फट्, योगिन्यस्त्राय फट्, दण्डास्त्राय फट्, महादण्डास्त्राय फट्, नागास्त्राय फट्, शिवास्त्राय फट्, ईशानास्त्राय फट्, पुरुषास्त्राय फट्, अघोरास्त्राय फट्, सद्योजातास्त्राय फट्, हृदयास्त्राय फट्, महास्त्राय फट्, गरुडास्त्राय फट्, राक्षसास्त्राय फट्, दानवास्त्राय फट्, श्याम नरसिंहास्त्राय फट्, त्वष्ट्रास्त्राय फट्, सर्वास्त्राय फट्, खः फट्, नः फट्, वः फट्, पः फट्, फः फट्, मः फट्, श्रीः फट्, फेः फट्, भूः फट्, भुवः फट्, स्वः फट्, मः फट्, जनः फट्, तपः फट्, सत्यं फट्, सर्वलोक फट्, सर्वपाताल फट्, सर्वतत्त्व फट्, सर्वप्राण फट्, सर्वनाडी फट्, सर्वकारण फट्, सर्वदेव फट्, ह्रीं फट्, श्रीं फट्, हूं फट्, स्रों फट्, स्त्रां फट्, लां फट्, वैराग्याय फट्, मायास्त्राय फट्, कामास्त्राय फट्, क्षेत्रपालास्त्राय फट्, हुंकारास्त्राय फट्, भास्करास्त्राय फट्, चंद्रास्त्राय फट्, विघ्नेश्वरास्त्राय फट्, गौह गां फट्, क्रों ख्रौं फट्, ह्रां ह्रौं फट्, भ्रामय भ्रामय फट्, संतापय संतापय फट्, छादय छादय फट्, उन्मूलय उन्मूलय फट्, त्रासय त्रासय फट्, संजीवय संजीवय फट्, विद्रावय विद्रावय फट्, सर्वदुरितं नाशय नाशय फट्, सकृदावर्तनादेव सर्वविघ्नान् विनाशयेत्, शतावर्तेन चोत्पातान् रणादौ विजयी भवेत्, घृतगुग्गुलहोमाच्च आसाध्यानपि साधयेत्, पठनात् सर्वशान्तिः स्यात् शस्त्रापाशुपतस्य च। ईश्वर उवाच। वक्षे पाशुपतास्त्रेण शान्तिजापादिपूर्वतः पादतः पूर्वनाशो हि फडन्तं चापदादिनोत्। ॐ नमो भगवते महापाशुपतायातुलबलवीर्यपराक्रमाय त्रिपञ्चनयनाय नानारूपाय नानाप्रहरणोद्यताय सर्वाङ्गरक्ताय भिन्नाञ्जनचयप्रख्याय शमशानवेतालप्रियाय सर्वविघ्ननिक्रन्तनरताय सर्वसिद्धिप्रदाय भक्तानुकम्पिने असंख्यवक्त्रभुजापादाय तस्मिन् सिद्धाय वेतालवित्रासिने शाकिनीशोभजनकाय व्याधिनिग्रहकारिणे पापभञ्जनाय सूर्यसोमाग्निनेत्राय विष्णुकवचाय खड्गवज्रहस्ताय यमदण्डवरुणापाशाय रुद्रशूलाय ज्वलजिह्वाय। सर्वरोगविद्रावणाय ग्रहनिग्रहकारिणे दुष्टनागक्षयकारिणे ॐ कृष्णपिङ्गलाय फट्, हूङ्कारास्त्राय फट्, वज्रहस्ताय फट्, शक्तये फट्, दण्डाय फट्, यमाय फट्, खड्गाय फट्, निर्ऋताय फट्, वरुणाय फट्, वज्राय फट्, पाशाय फट्, ध्वजाय फट्, अंकुशाय फट्, गदायै फट्, कुबेराय फट्, त्रिशूलाय फट्, मुद्गराय फट्, चक्राय फट्, पद्माय फट्, नागास्त्राय फट्, ईशानाय फट्, खेटकास्त्राय फट्, मुण्डाय फट्, मुण्डास्त्राय फट्, कङ्कालास्त्राय फट्, पिच्छिकास्त्राय फट्, शूरिकास्त्राय फट्, ब्रह्मास्त्राय फट्, शक्त्यस्त्राय फट्, गणास्त्राय फट्, सिद्धास्त्राय फट्, पिलिपिच्छास्त्राय फट्, गन्धर्वास्त्राय फट्, पूर्वास्त्रायै फट्, दक्षिणास्त्राय फट्, वामास्त्राय फट्, पश्चिमास्त्राय फट्, मन्त्रासाय फट्, शाकिन्यस्त्राय फट्, योगिन्यस्त्राय फट्, दण्डास्त्राय फट्, महादण्डास्त्राय फट्, नागास्त्राय फट्, शिवास्त्राय फट्, ईशानास्त्राय फट्, पुरुषास्त्राय फट्, अघोरास्त्राय फट्, सद्योजातास्त्राय फट्, हृदयास्त्राय फट्, महास्त्राय फट्, गरुडास्त्राय फट्, राक्षसास्त्राय फट्, दानवास्त्राय फट्, श्याम नरसिंहास्त्राय फट्, त्वष्ट्रास्त्राय फट्, सर्वास्त्राय फट्, खः फट्, नः फट्, वः फट्, पः फट्, फः फट्, मः फट्, श्रीः फट्, फेः फट्, भूः फट्, भुवः फट्, स्वः फट्, मः फट्, जनः फट्, तपः फट्, सत्यं फट्, सर्वलोक फट्, सर्वपाताल फट्, सर्वतत्त्व फट्, सर्वप्राण फट्, सर्वनाडी फट्, सर्वकारण फट्, सर्वदेव फट्, ह्रीं फट्, श्रीं फट्, हूं फट्, स्रों फट्, स्त्रां फट्, लां फट्, वैराग्याय फट्, मायास्त्राय फट्, कामास्त्राय फट्, क्षेत्रपालास्त्राय फट्, हूङ्कारास्त्राय फट्, भास्करास्त्राय फट्, चन्द्रास्त्राय फट्, विघ्नेश्वरास्त्राय फट्, गौः गां फट्, ख्रों ख्रौं फट्, ह्रां ह्रौं फट्, भ्रामय भ्रामय फट्, सन्तापय सन्तापय फट्, छादय छादय फट्, उन्मूलय उन्मूलय फट्, त्रासय त्रासय फट्, सञ्जीवय सञ्जीवय फट्, विद्रावय विद्रावय फट्, सर्वदुरितं नाशय नाशय फट्, सकृदावर्तनादेव सर्वविघ्नान् विनाशयेत्, शतावर्तेन चोत्पातान् रणादौ विजयी भवेत्, घृतगुग्गुलहोमाच्च आसाध्यानपि साधयेत्, पठनात् सर्वशान्तिः स्यात् शस्त्रापाशुपतस्य च। ईश्वर उवाच। वक्षे पाशुपतास्त्रेण शान्तिजापादिपूर्वतः पादतः पूर्वनाशो हि फडन्तं चापदादिनोत्। ॐ नमो भगवते महापाशुपतायातुलबलवीर्यपराक्रमाय त्रिपञ्चनयनाय नानारूपाय नानाप्रहरणोद्यताय सर्वाङ्गरक्ताय भिन्नाञ्जनचयप्रख्याय शमशानवेतालप्रियाय सर्वविघ्ननिक्रन्तनरताय सर्वसिद्धिप्रदाय भक्तानुकम्पिने असङ्ख्यवक्त्रभुजापादाय तस्मिन् सिद्धाय वेतालवित्रासिने। शाकिनीशोभजनकाय व्याधिनिग्रहकारिणे पापभञ्जनाय सूर्यसोमाग्निनेत्राय विष्णुकवचाय खड्गवज्रहस्ताय यमदण्डवरुणापाशाय रुद्रशूलाय ज्वलजिह्वाय सर्वरोगविद्रावणाय ग्रहनिग्रहकारिणे दुष्टनागक्षयकारिणे ॐ कृष्णपिङ्गलाय फट् हूङ्कारास्त्राय फट् वज्रहस्ताय फट् शक्तये फट् दण्डाय फट् यमाय फट् खड्गाय फट् निर्ऋताय फट् वरुणाय फट् वज्राय फट् पाशाय फट् ध्वजाय फट् अंकुशाय फट् गदायै फट् कुबेराय फट् त्रिशूलाय फट् मुदगराय फट् चक्राय फट् पद्माय फट् नागास्त्राय फट् ईशानाय फट् खेटकास्त्राय फट् मुण्डाय फट् मुण्डास्त्राय फट् कङ्कालास्त्राय फट् पिच्छिकास्त्राय फट् शूरिकास्त्राय फट् ब्रह्मास्त्राय फट् शक्त्यस्त्राय फट् गणास्त्राय फट् सिद्धास्त्राय फट् पिलिपिच्छास्त्राय फट् गन्धर्वास्त्राय फट् पूर्वास्त्रायै फट् दक्षिणास्त्राय फट् वामास्त्राय फट् पश्चिमास्त्राय फट् मन्त्रासाय फट् शाकिन्यस्त्राय फट् योगिन्यस्त्राय फट् दण्डास्त्राय फट् महादण्डास्त्राय फट् नागास्त्राय फट् शिवास्त्राय फट् ईशानास्त्राय फट् पुरुषास्त्राय फट् अघोरास्त्राय फट् सद्योजातास्त्राय फट् हृदयास्त्राय फट् महास्त्राय फट् गरुडास्त्राय फट् राक्षसास्त्राय फट् दानवास्त्राय फट् श्यां नरसिंहास्त्राय फट् त्वष्ट्रास्त्राय फट् सर्वास्त्राय फट् खः फट् नः फट् वः फट् पः फट् फः फट् मः फट् श्रीः फट् फेः फट् भूः फट् भुवः फट् स्वः फट् मः फट् जनः फट् तपः फट् सत्यं फट् सर्वलोक फट् सर्वपाताल फट् सर्वतत्त्व फट् सर्वप्राण फट् सर्वनाडी फट् सर्वकारण फट् सर्वदेव फट् ह्रीं फट् श्रीं फट् हूं फट् स्रों फट् स्त्रां फट् लां फट् वैराग्याय फट् मायास्त्राय फट् कामास्त्राय फट् क्षेत्रपालास्त्राय फट् हूङ्कारास्त्राय फट् भास्करास्त्राय फट् चन्द्रास्त्राय फट् विघ्नेश्वरास्त्राय फट् गौः गां फट् क्रों ख्रौं फट् ह्रां ह्रौं फट् भ्रामय भ्रामय फट् सन्तापय सन्तापय फट् छादय छादय फट् उन्मूलय उन्मूलय फट् त्रासय त्रासय फट् सञ्जीवय सञ्जीवय फट् विद्रावय विद्रावय फट् सर्वदुरितं नाशय नाशय फट् सकृदावर्तनादेव सर्वविघ्नान् विनाशयेत् शतावर्तेन चोत्पातान् रणादौ विजयी भवेत् घृतगुग्गुलहोमाच्च आसाध्यानपि साधयेत् पठनात् सर्वशान्तिः स्यात् शस्त्रापाशुपतस्य च। ईश्वर उवाच वक्षे पाशुपतास्त्रेण शान्तिजापादिपूर्वतः पादतः पूर्वनाशो हि फडन्तं चापदादिनोत्। ॐ नमो भगवते महापाशुपतायातुलबलवीर्यपराक्रमाय त्रिपञ्चनयनाय नानारूपाय नानाप्रहरणोद्यताय सर्वाङ्गरक्ताय। भिन्नाञ्जनचयप्रख्याय शमशानवेतालप्रियाय सर्वविघ्ननिक्रन्तनरताय सर्वसिद्धिप्रदाय भक्तानुकम्पिने असङ्ख्यवक्त्रभुजापादाय तस्मिन् सिद्धाय वेतालवित्रासिने शाकिनीशोभजनकाय व्याधिनिग्रहकारिणे पापभञ्जनाय सूर्यसोमाग्निनेत्राय विष्णुकवचाय खड्गवज्रहस्ताय यमदण्डवरुणापाशाय रुद्रशूलाय ज्वलजिह्वाय सर्वरोगविद्रावणाय ग्रहनिग्रहकारिणे दुष्टनागक्षयकारिणे ॐ कृष्णपिङ्गलाय फट्, हूङ्कारास्त्राय फट्, वज्रहस्ताय फट्, शक्तये फट्, दण्डाय फट्, यमाय फट्, खड्गाय फट्, नैर्ऋताय फट्, वरुणाय फट्, वज्राय फट्, पाशाय फट्, ध्वजाय फट्, अंकुशाय फट्, गदायै फट्, कुबेराय फट्, त्रिशूलाय फट्, मुदगराय फट्, चक्राय फट्, पद्माय फट्, नागास्त्राय फट्, ईशानाय फट्, खेटकास्त्राय फट्, मुण्डाय फट्, मुण्डास्त्राय फट्, कङ्कालास्त्राय फट्, पिच्छिकास्त्राय फट्, शूरिकास्त्राय फट्, ब्रह्मास्त्राय फट्, शक्त्यस्त्राय फट्, गणास्त्राय फट्, सिद्धास्त्राय फट्, पिलिपिच्छास्त्राय फट्, गन्धर्वास्त्राय फट्, पूर्वास्त्रायै फट्, दक्षिणास्त्राय फट्, वामास्त्राय फट्, पश्चिमास्त्राय फट्, मन्त्रासाय फट्, शाकिन्यस्त्राय फट्, योगिन्यस्त्राय फट्, दण्डास्त्राय फट्, महादण्डास्त्राय फट्, नागास्त्राय फट्, शिवास्त्राय फट्, ईशानास्त्राय फट्, पुरुषास्त्राय फट्, अघोरास्त्राय फट्, सद्योजातास्त्राय फट्, हृदयास्त्राय फट्, महास्त्राय फट्, गरुडास्त्राय फट्, राक्षसास्त्राय फट्, दानवास्त्राय फट्, श्याम नरसिंहास्त्राय फट्, त्वष्ट्रास्त्राय फट्, सर्वास्त्राय फट्, खः फट्, नः फट्, वः फट्, पः फट्, फः फट्, मः फट्, श्रीः फट्, फेः फट्, भूः फट्, भुवः फट्, स्वः फट्, मः फट्, जनः फट्, तपः फट्, सत्यं फट्, सर्वलोक फट्, सर्वपाताल फट्, सर्वतत्त्व फट्, सर्वप्राण फट्, सर्वनाडी फट्, सर्वकारण फट्, सर्वदेव फट्, ह्रीं फट्, श्रीं फट्, हूं फट्, स्रों फट्, स्त्रां फट्, लां फट्, वैराग्याय फट्, मायास्त्राय फट्, कामास्त्राय फट्, क्षेत्रपालास्त्राय फट्, हूङ्कारास्त्राय फट्, भास्करास्त्राय फट्, चन्द्रास्त्राय फट्, विघ्नेश्वरास्त्राय फट्, गौः गां फट्, क्रों ख्रौं फट्, ह्रां ह्रौं फट्, भ्रामय भ्रामय फट्, सन्तापय सन्तापय फट्, छादय छादय फट्, उन्मूलय उन्मूलय फट्, त्रासय त्रासय फट्, सञ्जीवय सञ्जीवय फट्, विद्रावय विद्रावय फट्, सर्वदुरितं नाशय नाशय फट्, सकृदावर्तनादेव सर्वविघ्नान् विनाशयेत्, शतावर्तेन चोत्पातान् रणादौ विजयी भवेत्, घृतगुग्गुलहोमाच्च आसाध्यानपि साधयेत्, पठनात् सर्वशान्तिः स्यात् शस्त्रापाशुपतस्य च। श्री आग्नेये महापुराणे श्री पाशुपतास्त्रस्तोत्रं श्री शिवार्पणमस्तु।